लेटेक् उपयुज्य पत्रलेखनं कथं करणीयमिति विषयकेऽस्मिन् पाठे भवद्भ्यः स्वागतम्। भवन्तः गवाक्षत्रयं पश्यन्तः सन्ति। एते गवाक्षाः लेटेक् उपयुज्य टाइपसेट् कर्तुम् आवश्यकानि त्रीणि सोपानानि सन्ति। सोर्स फाइल इत्यस्य निर्माणार्थं, पीडीएफ सङ्कलनार्थं, पीडीएफ रीडर द्वारा दर्शनार्थं च एते गवाक्षाः सन्ति। अत्र अहं मैक ओएस X मध्ये लभ्यमानं स्किम् पीडीएफ तन्त्रांशस्य उपयोगं करोमि, यतोहि एतत् प्रतिवारं सङ्कलनानन्तरं नूतनं पीडीएफ सञ्चिकां दर्शयति। विंडोज तथा लिनक्स कारकसंविधयोः कृते च एतादृशः तन्त्रांशः लभ्यते। सोर्स फाइल इतीदमवगम्य एकैकस्य समादेशस्य कार्यं पश्यामः। प्रथमपङ्क्तिः, एषा सञ्चिका लेटर डॉक्युमेंट वर्गस्य अस्ति इति वदति। 12 इति अक्षरस्य परिमाणं वर्तते। अत्र प्रथम अङ्गं लेखकस्य सङ्केतः अस्ति। अत्र सङ्केतः धनुरावरणस्य अन्तः अस्ति। एतस्य परिणामः फलितसञ्चिकायाः दक्षिणभागे उपरि दृश्यते। वामप्रह्वद्वयं नूतनपङ्क्तिम् आरम्भयति। इतः एतत् निष्कासयामि चेत् रक्षन्तु, पीडीएफ लेटेक् उपयुज्य सङ्कलनं च कुर्वन्तु। पश्यन्तु, पङ्क्तिद्वयं संयुज्य एका पङ्क्तिः अभवत्। पूर्वं वयं वामप्रह्वद्वयम् उपयुज्य लेटेक् मध्ये पङ्क्तेः विभाजनं कृतवन्तः। इदानीं वामप्रह्वद्वयं नास्ति, अतः लेटेक् पङ्क्तिविभाजनं कर्तुं न जानाति। वामप्रह्वे पुनः लिखामि। रक्षन्तु, सङ्कलनं च कुर्वन्तु। प्रतिवारं परिवर्तनानन्तरं सङ्कलनात् पूर्वं सञ्चिका रक्षणीया इति अवगन्तव्यम्। सङ्केतस्थले किमपि न लिखामि चेत् किं भवति इति पश्यामः। अत्र आगत्य अङ्कयतु, पङ्क्तेः अन्तं गत्वा सङ्केतं निष्कास्य रक्षयित्वा सङ्कलनं कुर्मः। पश्यन्तु, इतः सङ्केतः गतः। अद्यतनदिनाङ्कः अमेरिकादेशस्य शैल्यां मासः, दिनाङ्कः, संवत्सरः इत्येवं स्वयं दृश्यते। एतद् वयं /date/today इति समादेशम् उपयुज्य प्राप्तुं शक्नुमः। रिक्तस्थानं स्थापयित्वा दिनाङ्कस्य स्वयं दर्शनं निवारयितुं शक्नुमः। रक्षन्तु, सङ्कलनं कुर्वन्तु। दिनाङ्कः गतः। वयं यदि स्वयं दिनाङ्कं लेखितुम् इच्छामः तर्हि एवं लेखितुं शक्नुमः। 9th जुलै 2007। रक्षन्तु, सङ्कलनं कुर्वन्तु। दिनाङ्कः दृश्यते इदानीम्। एतस्मिन् दिनाङ्के एषः पाठः प्रथमवारम् आरचितः। सङ्कलनं कृते सति भारतीयशैल्यां दिनाङ्कः फलितसञ्चिकायां दृश्यते। सङ्केतं पुनः लिखामः। सङ्कलनानन्तरं सञ्चिका पुनः तस्याः पूर्वरूपं प्राप्तवती। सिग्नेचर इत्यस्य समादेशस्य स्थानं पत्रस्य अधोभागे अस्ति। वयं सञ्चिकाम् आरभ्य अनन्तरं पत्रिकां पश्यामः। पत्रप्रतीच्छकस्य सङ्केतः प्राथम्येन भवति। पत्रस्य वामभागे उपरि एषः सङ्केतः भवति। एतत् पत्रम् अहं श्री NK सिन्हा महोदयं प्रति लिखामि। /opening इति समादेशः प्रतीच्छकस्य सङ्केतं सूचयितुमस्ति। भवन्तः अवगतवन्तः स्युः यत् लेटेक् समादेशाः सर्वे वामप्रह्वेन सह आरभ्यन्ते इति। पत्रस्य विषयः तदनन्तरम् आरभ्यते। नूतनानुच्छेदः रिक्तपङ्क्त्या सह आरभ्यते।
अत्र आगच्छामि। इदानीं वे आरे इति वाक्यमारभ्यते अत्र। एतत् नूतनपङ्क्तिं प्रति आनयामः। एका रिक्तपङ्क्तिः योजिता मया। रक्षामि। सङ्कलयामि। नूतनानुच्छेदः आरब्धः इति अवलोकयन्तु। नूतनानुच्छेदेन सह लेखः पुटद्वयं यावत् आवृतम्। इदानीम् अक्षरपरिमाणं 10 कुर्मः चेत् लेखः एकस्मिन्नेव पुटे समाप्यते वा इति पश्यामः। तत् कुर्मः। रक्षामः। सङ्कलयामः। पश्यन्तु, सम्पूर्णः लेखः इदानीम् एकस्मिन्नेव पुटे परिसमाप्तः। अक्षरपरिमाणं 12 कुर्मः। एतम् अनुच्छेदमपि निवारयामि। सङ्कलनं करोमि। समीचीनम्। अहमिदानीम् इटेमाइज़ इत्यस्य विवरणं कर्तुमिच्छामि। इटेमाइज़ समादेशः बेगिन् तथा एण्ड इटेमाइज़ समादेशाभ्याम् आरच्यते। /item इति आरभ्य यानि वाक्यानि भवन्ति तानि बुलेट्स् भवन्ति। बुलेट्स् इत्यस्य स्थाने सङ्ख्यां प्रकटयितुं शक्नुमः वा? इटेमाइज़ इति पदस्य स्थाने एनुमेरते इति योजयन्तु। इदानीम् एतत् एनुमेरते इति परिवर्तयामः। रक्षन्तु। प्रतिवारं सञ्चिकायाः रक्षणमिति उत्तमः अभ्यासः। पुनः सङ्कलनं कुर्वन्तु। इदानीं सर्वाणि अपि बुलेट्स् सङ्ख्यारूपेण परिवर्तितानि अभवन्। लेखस्य अन्ते युवर्स् सिन्सियरली इति लिखामः। एतत् अत्र दृश्यते। हस्ताक्षरस्य विषये मया पूर्वमेव उक्तम्। अन्ततः सीसी इति समादेशः पत्रस्यास्य अन्यप्रतीच्छकान् अपि सूचयति। लेखस्य समापनं एण्ड लेटर इति समादेशेन कुर्मः। सञ्चिकायाः समापनं एण्ड डॉक्युमेंट इति समादेशेन कुर्मः। सञ्चिकायाः विषयान् परिवर्त्य अवलोकयन्तु। यावत्पर्यन्तं भवन्तः आत्मविश्वासं न प्राप्नुवन्ति तावत्पर्यन्तम् एकवारम् एकपरिवर्तनम् एव कृत्वा रक्षणं सङ्कलनं च कुर्वन्तु। मया मैक मध्ये पत्रलेखनविषये उक्तं चेदपि सा एव सोर्स फाइल अथवा सञ्चिका लिनक्स अथवा विंडोज सङ्गणकेषु च कार्यं करोति। अत्र इदं ट्युटोरियल् समाप्यते। अस्य पाठस्य अनुवादकः ऐ ऐ टी बाम्बेतः राकेशः, प्रवाचकः ऐ ऐ टी बाम्बेतः वासुदेवः। धन्यवादः।